सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। षट्चत्वारिंशत्तमः श्लोकः। ललाटं लावण्यद्वितिविमलमाभाति तव यद्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासादुभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः। पदच्छेदः। ललाटं लावण्यद्युतिविमलम् आभाति तव यत् द्वितीयं तत् मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयम् अपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः। अन्वयः। हे भगवति, तव यत् ललाटं लावण्यद्वितिविमलम् आभाति तत् मकुटघटितं द्वितीयं चन्द्रशकलं मन्ये। उभयम् अपि विपर्यासन्यासात् मिथः सम्भूय च सुधालेपस्यूतिः राकाहिमकरः परिणमति। भगवत्याः ललाटं स्तौति। हे मातः, हे भगवति, तव यत् भवत्याः यत् ललाटं निटिलं फालदेशः लावण्यद्वितिविमलं लावण्यं सौन्दर्यं तारल्यं लावण्यमेव द्वितिः तया विमलं द्वितिः कान्तिः ज्योत्स्ना तया विमलं स्निग्धं निर्मलं तथा आभाति। ललाटं लावण्यद्वितिविमलम् आभाति आसमन्तात् भाति शोभते। तत् लावण्यद्वितिविमलम् आभाति यत् ललाटं तत् मकुटघटितं द्वितीयं चन्द्रशकलं मन्ये। तत् तस्मात् कारणात् ललाटं मकुटघटितं द्वितीयं चन्द्रशकलं मन्ये। मकुटघटितं मकुटे घटितं किरीटे खचितं किरीटकलितं द्वितीयं चन्द्रशकलं चन्द्रार्धखण्डं मकुटशकलमिति। प्रथमं चन्द्रशकलं किरीटे अस्ति एव। ललाटं द्वितीयं चन्द्रशकलं मन्ये। मन्ये शङ्के तर्कयामि। दिव्याः ललाटं किरीटकोटिस्थस्य अर्धचन्द्रस्य अपरम् अर्धमिव प्रकाशते इति। सम्पूर्णं चन्द्रमण्डलं खण्डयित्वा तस्य अर्धभागेन तव ललाटं निर्मितमस्ति इति भावः। अग्रे वर्णयति। उभयमपि अर्थात् ललाटात्मकं चन्द्रशकलं किरीटस्थं चन्द्रशकलं च देव्याः किरीटे शोभमानम् ऊर्ध्वमुखं चन्द्रखण्डं तथा ललाटरूप अधोमुखं द्वितीय चन्द्रखण्डं च उभयमपि विपर्यासन्यासात् व्यत्यासतः न्यासात् विपरीतरीत्या संस्थापनात् विपरीत आचरणेन कोणाभ्यां कोणसंयोगात् शृङ्गचतुष्कसम्मेलनेन ललाटम् अवकोणं वर्तते। चन्द्रशकलं ललाटस्य उपरि किरीटे ऊर्ध्वशृङ्गं वर्तते। उभयोः विपर्यासन्यासात् मिथः एवम् अन्योन्यं सम्भूय च मिलित्वा व्यत्यासतः न्यासात् समीकृत्य सन्धाने कृते। चकारः अतिशयवाची। अवकोण ऊर्ध्वकोणयोः ललाट चन्द्रशकलयोः वैपरीत्येन न्यासात् सुधालेपस्यूतिः सन् सुधायाः अमृतस्य लेपः रसः विलेपनं तस्य स्यूतिः सीवनं यस्य सः सुधालेपस्यूतिः अमृतरससान्द्रः इत्यर्थः।
अमृतरसलिप्तः सन् खण्डद्वयमपि अभिमुखं योजयित्वा सुधालेपः क्रियते चेत् सुधालेपः लेपनद्रव्यमस्ति शुभ्रवर्णे भवति एवं सुधालेपः क्रियते चेत् पूर्णचन्द्रः भवति इति वा अर्थः उभयोः विपर्यासन्यासात् सुधालेपस्यूतिः राकाहिमकरः परिणमति राका पूर्णचन्द्रसहिता पूर्णिमा राकेन्दु इति श्रुतं किल हिमः शीतलः करः किरणः हिमः करः यस्य हिमकरः चन्द्रः राकायां पूर्णिमायां हिमकरः चन्द्रः पूर्णचन्द्रः पूर्णिमाचन्द्रः राकाहिमकरः परिणमति ताद्रूप्यं भजति सम्पद्यते पूर्णचन्द्ररूपान्तरं प्राप्नोति ऊर्ध्वमुखस्य मकुटचन्द्रार्धस्य अधोमुखस्य च ललाटरूपचन्द्रार्धस्य विपर्यासन्यासात् वैपरीत्येन सन्निवेशात् परस्परसम्मुखतया सन्धानं क्रियते चेत् तदा सुधालेपस्यूतिः राकाहिमकरः पूर्णचन्द्रः परिणमति ललाटं लावण्यद्वितिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासादुभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।